प्रधानमंत्री नरेंद्र मोदी अद्य द्विदिनात्मिकीं यात्रामुद्दिश्य छत्तीसगढ़ोत्तरप्रदेश तेलंगाना राजस्थान राज्येषु गच्छति। तत्र विभिन्नानां परियोजनानां शिलान्यासम् उद्घाटनं च करिष्यति। एतासु परियोजनासु प्रायः 50 कोटिरूप्यकाणां व्ययः निर्धारितः अस्ति। प्रधानमंत्री अद्य रायपुरे प्रायः 400 कोटिरूप्यकात्मिकां राष्ट्रीय राजमार्ग परियोजनां समेत्य अनेकासां विकास परियोजनानाम् आधारशिलां स्थापयिष्यति। तत्रैव उत्तरप्रदेशस्य गोरखपुरतः वंदे भारत एक्सप्रेस इति द्रुतगामी रेलयानद्वयं हरितध्वज प्रदर्शन पुरस्सरं प्रवर्तयिष्यति। वाराणसी नगरे अनेकासां विकास परियोजनानाम् उद्घाटनं करिष्यति। कृषि कृषक कल्याण मंत्रालयः अद्य प्रभृति नवदिल्ल्यां द्विदिनात्मकं चिन्तन शिविरम् आयोजयति। कार्यक्रमे जलवायु समनुकूल कृषि समाङ्किकीय प्रविधेः उपयोगं कृषि निर्यातं च उद्दिश्य तेषां समेधनपरकेषु विषयेषु भविष्यति विमर्शः। भारतस्य G20 समूहस्य अध्यक्षतायाः अन्तर्गतं बेंगलुरुनगरे अन्तरिक्षार्थव्यवस्थाक्षेत्रस्य प्रतिनिधीनां चतुर्थम् उपवेशनं प्रवर्तमानमस्ति। अद्य उपवेशनस्य अन्तिमे दिने अन्तरिक्षोद्योगसहयोगम् अवलम्ब्य भविष्यति चर्चा। B2B इत्येतेन सम्मेलनेन सममेव उद्योगानां प्रतिनिधयः प्रस्तावम् उपस्थापयिष्यन्ति। तंजानिया यात्रारतः विदेशमन्त्री डॉक्टर एस जयशंकरः अद्य दार ए सलाम इत्येतन्नगरं गमिष्यति। तंजानिया देशस्य समकक्षेण समं 10 भारत तंजानिया संयुक्तायोगस्य उपवेशने करिष्यति। असौ सहाध्यक्षताम्। अथ क्रीडावार्तासु वर्षस्य तृतीयस्य ग्रैंड स्लैम विम्बल्डन इत्येतस्य स्पर्धाक्रमनिर्णये विचलनात्मकं प्रदर्शनम्। पुरुषैकलवर्गे 4 क्रमाङ्कासीनः कैस्पर रूड इत्येषः द्वितीये चक्रे पराजयं प्राप्य क्रीडातः बहिर्भूतः। ब्रिटेनदेशस्य क्रीडकः लियाम ब्रॉडी इत्येषः तं पराजितवान्। महिलैकलवर्गे तृतीय क्रमाङ्कासीना राइबेकेना सम्प्राप्तवती तृतीयचक्रे प्रवेशम्। अपि च तृतीय एशेज निकषस्पर्धायाः प्रथमे दिने ऑस्ट्रेलिया दलेन 63-200 धावनाङ्काः अर्जिताः। मिशेल मार्स इत्येतेन शताधिकाः धावनाङ्काः अर्जिताः। मार्क वुड इत्येतेन 5 क्रीडकाः बहिष्कृताः। इंग्लैंड दलेन तावत् खेलावसानं यावत् 68 धावनाङ्काः समर्जिताः। अभिवादे अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ विस्तृतीकृताः वार्ताः। प्रधानमंत्री नरेंद्र मोदी अद्य द्विदिनात्मिकीं यात्राम् उद्दिश्य छत्तीसगढ़ोत्तरप्रदेश तेलंगाना राजस्थान राज्येषु गच्छति। तत्र विभिन्नानां परियोजनानां शिलान्यासम् उद्घाटनमपि करिष्यति। एतासु परियोजनासु प्रायः 50 कोटिरूप्यकाणां व्ययः निर्धारितः अस्ति। प्रधानमंत्री रायपुरे तावत् प्रायः 400 कोटिमुद्रायाः राष्ट्रीय राजमार्ग परियोजनाः समेत्य अनेकासां विकास परियोजनानाम् आधारशिलां स्थापयिष्यति। प्रधानमंत्री आयुष्मान भारत इत्येतस्य अन्तर्गतं लाभार्थिभ्यः 75 लक्षपत्राणां वितरणस्य अपि शुभारम्भं करिष्यति। तत्रैव प्रधानमंत्री उत्तरप्रदेशस्य गोरखपुरतः वंदे भारत एक्सप्रेस इति द्रुतगामी रेलयानद्वयं हरितध्वज प्रदर्शन पुरस्सरं प्रवर्तयिष्यति। वाराणसी नगरे अनेकासां विकास परियोजनानाम् उद्घाटनमपि प्रधानमंत्री करिष्यति। कृषि कृषक कल्याण मंत्रालयः अद्य प्रभृति नवदिल्ल्यां द्विदिनात्मकं चिन्तन शिविरम् आयोजयति। कार्यक्रमे कृषिक्षेत्रे सञ्जातायाः प्रगतेः समीक्षया सममेव जलवायु समनुकूल कृष्याङ्किकीय प्रविधेः उपयोगस्य विषये अथ कृषिनिर्यातस्य समेधनपरेषु विषयेषु अपि विमर्शः भविष्यति। अवधेयास्पदमस्ति यत् भविष्ये निर्यातं समेधितुं भारतीय कृषिक्षेत्रस्य आधुनिकीकरणं विधीयमानमस्ति। अत्र कार्यक्रमे केन्द्रीय कृषिमन्त्री नरेंद्र सिंह तोमरः, कृषि कृषक कल्याण राज्यमंत्री कैलाश चौधरी अथ शोभाकरन दलाजेः अपि सम्मिलिताः भविष्यन्ति।
प्रधानमंत्री नरेंद्र मोदी अद्य गीता प्रेस इत्येतस्याः पुस्तकप्रकाशनसंस्थायाः शताब्दी समापन समारोहे सहभागितां कर्तुं गोरखपुरं गमिष्यति। कार्यक्रमावधौ प्रधानमंत्री गीता प्रेस इत्यत्र प्रकाशनपरिसरे निर्मितस्य लीलाचित्रमन्दिरस्य अवलोकनमपि करिष्यति। G20 इति समूहस्य भारतीयाध्यक्षतायाः अन्तर्गतं बेङ्गलूरुनगरे अन्तरिक्षार्थव्यवस्थाक्षेत्रस्य प्रतिनिधीनां चतुर्थम् उपवेशनं प्रवर्तमानमस्ति। अद्य उपवेशनस्य अन्तिमे दिने अन्तरिक्षोद्योगसहयोगम् अवलम्ब्य चर्चा भविष्यति। B2B इत्येतेन सम्मेलनेन सममेव उद्योगानां प्रतिनिधयः अत्र प्रस्तावम् अपि उपस्थापयिष्यन्ति। अन्तरिक्षोद्योगनेतॄणाम् उपवेशनस्य प्रथमे दिने 27 देशानां प्रतिनिधयः 33 उद्यमिप्रतिनिधयः सहभागितां कृतवन्तः। अफ्रीका महाद्वीपस्थस्य तंजानिया देशस्य जंजीबारद्वीपस्य यात्रायां विदेशमन्त्री डॉक्टर एस जयशंकरः अस्ति। ध्यातव्यमस्ति यत् हिन्दमहासागरे स्थितस्य एतस्य द्वीपस्य सामरिकं महत्त्वम् अतीव अधिकम्। यात्राकाले विदेशमन्त्री डॉक्टर एस जयशंकरः जंजीबारद्वीपस्य स्टोन टाउन इत्येतत् नगरं गत्वा अत्र विशेषं गुजराती सम्बन्धम् अनुभूतवान्। विदेशमन्त्री डॉक्टर एस जयशंकरः जंजीबारस्य आर्यसमाजस्य अथ श्री शिवशक्तिमन्दिरस्य च यात्रां कृतवान्। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः ह्यः नागपुरस्य राजभवने जनजातीयसमूहेन समं सम्मेलनं समाचरितवती। अत्रावसरे सांस्कृतिककार्यक्रमाः अपि प्रस्तुतं गताः। राष्ट्रपतिवर्या स्वीये सम्बोधने उक्तवती यत् देशे भूयोऽपि 700 जनजातीयाः समुदायाः सन्ति। एतेषु 75 समूहाः अत्यधिकवञ्चितवर्गे समाविशन्ति। प्रशासनेन तावत् तेषां हितं निध्याय यथावश्यकं कार्याणि विधीयन्ते। देश में 700 से ज्यादा आदिवासी समुदाय रहते हैं। उनमें से 75 ऐसे भाई बहन हैं जो सबसे पिछले हैं। उनमें से 700 में से 75, शायद और भी ज्यादा होंगे। ऐसे नहीं कि पीबीटीजी या आदिवासियों के लिए गवर्नमेंट व्यवस्था नहीं कर रहे थे, इसलिए मिशन मोड पे थोड़ा एक कदम एक गवर्नमेंट तो थोड़ा ज्यादा ही सचेतित है आप लोगों को आगे लाने के लिए। मुझे लगता है ये जो व्यवस्था किया गया है, अब ये योजना का नाम प्रधानमंत्री जनजाति मिशन योजना, पीबीटीजी मिशन योजना, और एक मिशन मोड में W20 इत्यस्य अथ संगीत नाटक एकेडमी इत्येतस्य संयुक्ततत्त्वावधाने एकं महत्त्वपूर्णम् उपवेशनं केन्द्रीय संस्कृत विश्वविद्यालये समायोजितम् अभवत्। ध्यातव्यमस्ति यत् उपवेशनम् एतत् केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतेः श्रीनिवास वरखेडिवर्यस्य अथ SNA इत्येतस्याः संस्थायाः यज्ञसेनी समाख्यस्य ऐतिहासिक राष्ट्रीय सम्मेलन समायोजनस्य अध्यक्षायाः संध्या पुरेचा वर्यायाः सान्निध्ये समभवत्। दिल्ली संस्कृत अकादमी विवेकानंद महाविद्यालयोः संयुक्त तत्त्वावधाने विवेकानंद महाविद्यालयस्य सभागारे भारतीयाख्यान परंपरा विषये ह्यः संगोष्ठ्याः आयोजनं जातम्। एतस्यां संगोष्ठ्यां जवाहरलाल नेहरू विश्वविद्यालयस्य पूर्व समकुलपतिः प्रोफेसर कपिल कपूरः मुख्यवक्ता आसीत्। अत्र उक्तं गतं यत् जगति प्रायः 46 संख्याकाः सभ्यताः आसन्, यासु बह्व्यः कालान्तरेण क्रमशः विलुप्ताः एव, परन्तु भारतीय दर्शनं परंपरा वैभवं च सर्वथा नैरन्तर्येण समेधमानमेव। वस्तुतः एतस्य मुख्यकारणं संस्कृतज्ञानस्य आधारेण अन्विता अस्मदीया संस्कृतिः इत्येव। आख्यानपरम्परा समग्रा अपि वस्तुतः भारतीयसंस्कृतेः एव प्राप्ता अस्ति, या पुराणसाहित्यस्थितेः आधुनिककालं यावत् प्रचलति। तावत् सम्मेलनस्य उद्देश्यम् अथ आख्यानपरम्परायाः माहात्म्यादिकं तत्र उपस्थितैः विद्वद्भिः
पुरस्कृतम्। अद्यतनीया शिक्षा व्यग्रा वर्तते। अद्यतनीया कथं शिक्षा समग्रा भवेत् तत्र भारतीय ज्ञान परंपरायाः आख्यान परंपरायाः पुनः समावेशः भवेत् इति अहं कल्पयामि। एतदर्थम् अधुना अस्मिन् महाविद्यालये इमं विषयं पुरस्कृत्य अयं यः कार्यक्रमः प्रचाल्यते तस्य कृते अस्य विद्यालयस्य पुरोधारः नूनं वर्धापनेन वर्धनीयाः सत्करणीयाः सन्ति इति तेषां कृते अहं वर्धापनं सत्कारं च बारं प्रयच्छामि। हम इस कॉलेज में एक सेंटर खोलना चाहते हैं जिसका नाम हम विकसित सेंटर रख रहे हैं। उसका पूरा फॉर्म होगा विवेकानंद इंडियन नॉलेज सिस्टम्स एंड इंडियन ट्रेडिशन सेंटर। और हम चाहते हैं कि इसके माध्यम से जो हमारे टेक्स्ट्स हैं, नॉलेज टेक्स्ट है, उनको हम आसान तरीके से अपने स्टूडेंट्स और अपने फैकल्टी और आम जनता तक पहुंचा पाएं। यही हमारा विषय रहेगा। वर्षस्य तृतीयस्य ग्रैंड स्लैम विम्बल्डन् इत्येतस्य स्पर्धाक्रमनिर्णये विचलनात्मकं प्रदर्शनं जातम्। पुरुषैकलवर्गे चतुःक्रमाङ्कासीनः कैस्पर रूड इत्येषः द्वितीये चक्रे पराजयं प्राप्य क्रीडातः बहिर्भूतः। ब्रिटेनदेशस्य क्रीडकः लियाम ब्रॉडी इत्येषः तं पराजितवान्। महिलैकलवर्गे तावत् तृतीयक्रमाङ्कासीना रायबेकिना सम्प्राप्तवती स्पर्धायाः तृतीयचक्रे प्रवेशम्। तृतीयायाः एशेज निकेश स्पर्धायाः प्रथमे दिने ऑस्ट्रेलिया दलेन 63,200 धावनाङ्काः अर्जिताः। मिशेल मार्श इत्येतेन शताधिकाः धावनाङ्काः अर्जिताः। मार्क वुड इत्येतेन 5 क्रीडकाः बहिष्कृताः। तावत् इंग्लैंड दलेन खेलावसानं यावत् 68 धावनाङ्काः समर्जिताः। प्रिय दर्शकाः, भवत्सु बहुषु जनेषु संस्कृतप्रचाराय संस्कृतविलाससंवर्धनाय च अनूदितसंस्कृतगीतानि प्रति अपि अनुरागः भवेदेव इति निध्याय अस्मदीय साप्ताहिके वार्तावलीकार्यक्रमे अनूदितगीतानि प्रचाल्यन्ते। एतस्मिन् क्रमे तत्कार्यक्रमातिरिक्तम् अपि 8 वादने प्रसारयिष्यमाणे नया सवेरा इत्यस्मिन् हिन्दी कार्यक्रमे डीडी न्यूज़ इत्यत्र भवन्तः विशिष्टं संस्कृतसंस्करणपरं गीतं द्रष्टुं श्रोतुं च शक्नुवन्ति। रोदिति मञ्जिरसिञ्जितम् उक्रन्दति श्वासस्वरजातं मुनिशः वयति त्वां चित्तम्। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।